बाधानाशक मंत्र। शत्रुमर्दिनी। ॐ त्वमेव साक्षात् शत्रुमर्दिनी साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। श्री अंबिका देवी। ॐ त्वमेव साक्षात् श्री अंबिका देवी साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। मधुसूदन। ॐ त्वमेव साक्षात् मधुसूदन साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। तारकासुरसंहन्त्री। ॐ त्वमेव साक्षात् तारकासुरसंहन्त्री साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। निशुम्भशुम्भसंहन्त्री। ॐ त्वमेव साक्षात् निशुम्भशुम्भसंहन्त्री साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। श्री दुर्गा माता जगदम्बा। ॐ त्वमेव साक्षात् श्री दुर्गा माता जगदम्बा साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। श्री रक्षाकरी। ॐ त्वमेव साक्षात् श्री रक्षाकरी साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। राक्षसघ्नी। ॐ त्वमेव साक्षात् राक्षसघ्नी साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। श्री चामुंडा। ॐ त्वमेव साक्षात् श्री चामुंडा साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। मधुकैटभहन्त्री। ॐ त्वमेव साक्षात् मधुकैटभहन्त्री साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। नरकान्तक। ॐ त्वमेव साक्षात् नरकान्तक साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। श्री शिवशक्तिपुत्र कार्तिकेय। ॐ त्वमेव साक्षात् श्री शिवशक्तिपुत्र कार्तिकेय साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। श्री कार्तिकेय। ॐ त्वमेव साक्षात् श्री कार्तिकेय साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। सर्वासुरमर्दिनी। ॐ त्वमेव साक्षात् सर्वासुरमर्दिनी साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। सर्वबाधा विनाशिनी। ॐ त्वमेव साक्षात् सर्वबाधा विनाशिनी साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। सर्व असत्य गुरुमर्दिनी। ॐ त्वमेव साक्षात् सर्व असत्य गुरुमर्दिनी साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः। सर्वभयहारिणी रुद्ररूपा। ॐ त्वमेव साक्षात् सर्वभयहारिणी रुद्ररूपा साक्षात् श्री आदिशक्ति माताजी श्री निर्मला देव्यै नमो नमः।